अस्तु मन्यः मङ्गलाचरणं करिष्यामः। ॐ विश्वानिदेव सवितर्दुरितानि परासु वा यद्भद्रं तन्न आसु वा वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च नतोऽस्मि मुनित्रयम् नित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुद्यं विरच्यते श्रौत्रारहन्ति चणैर्गुण्यैर्महर्षिभिरहृदिमम् तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुत्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः पाणिनिकात्यायनपतञ्जलिभ्यः शब्दविद्यासम्प्रदायकर्तृभ्यो नमर्षिभ्यो मुनिभ्यो गुरुभ्यश्च नमो नमः। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। अस्माभिः गते पाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं तावत् वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे षट्षष्टः पाठः अथवा षट्षष्टितमः पाठः गतपाठः प्रवृत्तः। तत्र वयम् आदौ सूत्रं पठितवन्तः स्थः कच इति। एकक्षणं। स्थः कच इति सूत्रं वयं पठितवन्तः। तत्र सुबन्ते कस्मिंश्चित् उपपदे उपसर्गभूते सुबन्ते अथवा उपसर्गभिन्ने सुबन्ते उपपदे स्था धातोः कप् प्रत्ययः भवति। किञ्च चकारात् अत्र क प्रत्ययः अपि क्विप् प्रत्ययः अपि भवति इति सूत्रस्य अर्थः अस्माभिः दृष्टः। ततः अत्र कप्रत्ययपक्षे संस्थः इति उदाहरणं साधितं। किप्रत्ययपक्षे संस्थाः इति च उदाहरणं साधितम्। ततः शमिधातोः संज्ञायाम् इत्यनेन अच् प्रत्ययः अत्र न भवतु तदर्थम् एषः विशेषेण सूत्रारम्भः कृतः। किञ्च तत्र अ, नाम तस्य बाधनाय एतस्य सूत्रस्य चारितार्थ्यम् अथवा प्रयोजनं भवति इति ग्रन्थकारेण अस्माकं कृते सिद्धान्तः बोधितः। तदनन्तरं मान्यः णिनि प्रत्ययविधायकं सूत्रं पठितं सुप्यजातौ णिनिस्ताच्छील्ये इति। अस्य तदेव अजात्यर्थे सुपि धातोः णिनिः स्यात् ताच्छील्यदेवत्ये इति अर्थः अस्माभिः दृष्टः। तत्र उष्णं भोक्तुं शीलं यस्य भवति स उष्णभोजी भवति अथवा उदाहरणान्तरं दृष्टं शीतं भुङ्क्ते तच्छीलम् इति शीतभोजी इति भवति। अजातिवाचकम् उपपदं सुबन्तम् अत्र उपपदम् अपेक्षितम्। अतः यत्र तु जातिवाचकं सुबन्तम् उपपदम् अस्ति तत्र तु एषः णिनिः न भवति। तत्र वाक्यमेव भवति ब्राह्मणान् आमन्त्रयिता इत्येव भवति। ब्राह्मणमन्त्री इति णिनिः प्रत्ययः न भवति। तदनन्तरं ताच्छील्यार्थः अपि अपेक्षितः। ताच्छील्यार्थः यदि नास्ति तदापि एषा व्यवस्था न भवति। अतः उष्णं भुङ्क्ते कदाचित् नाम तस्य स्वभावः नास्ति कदाचिदेव उष्णभोजनं करोति इति अत्रापि णिनिः प्रत्ययः न भवति इति तत्र विचारितम्। ततः काशिकाग्रन्थस्य कश्चन विशेषः अत्र दृष्टः। यत् इह वृत्तिकारेण उपसर्गभिन्ने एव सुपीणिनिः इति व्याख्याय नाम उपसर्गभिन्नमेव सुबन्तमत्र अपेक्षितमिति व्याख्या कृता। ततः एकं वार्तिकं तेन रचितम् उत्प्रतिभ्याम् आङ्सर्तेरुपसङ्ख्यानम् इति नाम उत प्रति एतद्वयं यदा उपसर्गरूपेण सृधातोः पूर्वं पठ्यते तदा अपिणिनि प्रत्ययः करणीयः। हरदत्तमाधवादिभिः च तदेव अनुसृतं नाम पश्चात्
काशिका व्याख्यातारः हरदत्तादयः केचन सन्ति माधवः च माधवाचार्यश्च तैरपि तदेव अनुसृतं वर्तते परन्तु एतद् विरुद्धं भवति अतः भाष्यविरोधात् इदम् उपेक्ष्यम् अस्य अङ्गीकारः न करणीयः यतोहि उपसर्गे अपि अनुपसर्गे अपि एषः सुप्यजातो णिनिस्ताच्छील्येत्यनेन सूत्रेण विधीयमानः णिनिः प्रसिद्धः दृश्यते वाङ्मये प्रयोगे किञ्च सूत्रकारेण तत्र निषेधः अपि न कृतः अस्ति यत् उपसर्गः न भवेत् इति तत्र प्रयोगः दर्शितः सः बभूव उपजीविनाम् इति उपजीविनाम् उपसर्गपूर्वक जीवधातोः णिनिः अनुयायिवर्गः अनुपसर्गपूर्वक या धातोः णिनिः पतत्यधो धाम विसारि अत्र विसर्गपूर्वकात् सृधातोः णिनिः नवञ्चनीयाः प्रभवः अनुजीविभिः अनुपसर्गपूर्वकात् जीवधातोः णिनिः एवम् अत्र णिनिप्रत्ययाः वाङ्मये शिष्टैः कृताः दृश्यन्ते अतः उपसर्गे उपपदे एषः णिनिः न भवति इति तथा सिद्धान्तः यदि काशिकाकारेण उक्तः वर्तते तर्हि सः सिद्धान्तः नाङ्गीकर्तुं शक्यते भाष्यविरोधः सः सिद्धान्तः भवति इति वयं तत्र गते पाठे विस्तरेण चर्चितवन्तः मान्याः एतावान् विषयः गते पाठे पठितः अभूत् भवतां पठिते अस्मिन् भागे यदि कश्चन प्रश्नः भवन्तः प्रष्टुमर्हन्ति अन्यथा वयम् इदानीम् अग्रिमस्य सप्तषष्टस्य पाठस्य आरम्भम् अत्र कर्तुम् इच्छामः आम् सप्तषष्टः सप्तषष्टितमः पाठः 67th अस्तु आम् तत्र इदानीमग्रे वार्तिकं किञ्चन वर्तते मन्यः तद् वार्तिकम् अस्ति साधुकारिण्युपसङ्ख्यानम् इति हम्म? एतद् वार्तिकं किं कथयति अ, तत्र हम्म, वार्तिकं तु अन्यदपि अस्ति तस्य अर्थं पश्चात् पश्यामः आदौ साधुकारिण्युपसङ्ख्यानम् इत्यपि वयं पश्यामः नाम तत्र साधुकारी यः अस्ति साधु करोति इति साधुकारी साधु नाम सुष्ठु उत्तमं निपुणतया अतः साधुकारिणि अर्थे गम्यमाने साधुकारी साधु करोति इति अर्थे गम्यमाने अपि धातुभ्यः णिनि प्रत्ययः वक्तव्यः इति अस्य वार्तिकस्य अर्थः भवति सम्यक् अत्रैव एकं वार्तिकम् अन्यदपि अस्ति ब्रह्मणि वदः हम्म? अस्य अर्थः वर्तते ब्रह्मन् इति उपपदे वदधातोः अपि णिनि प्रत्ययः करणीयः तर्हि अत्र प्रश्नः उदेति किं साधुकारिण्यर्थे साधुकारी इति अर्थे धातोः णिनि प्रत्ययः सूत्रेणैव भवितुं नार्हति वा सुप्यजातो णिनिस्ताच्छील्य तत्र ताच्छील्यः उक्तः साधुकार्यर्थः नोक्तः साधुकार्यर्थः नोक्तः चेदपि अनुक्तस्य किं तत्र सा तच्छीलार्थोऽपि भवतु साधुकार्यर्थोऽपि भवतु अतः सूत्रेणैव णिनिः साधयितुं शक्यते खलु साधुदायी इत्यत्र एवं ब्रह्मन् इति उपपदे अपि वदधातुः णिनि प्रत्ययः सूत्रेणैव साधयितुं शक्यते खलु तर्हि किमर्थम् एतद् वार्तिकद्वयम् तस्य उत्तरं ददाति किम् अताच्छील्यार्थं वार्तिकद्वयम् एवमस्ति नाम एतद् वार्तिकद्वयं तच्छीलात् भिन्नार्थे अपि णिनिः भवतु तदर्थम् अस्ति एवं खलु
तच्छीलादपि भिन्नार्थे णिनि भवतु तदर्थमस्ति तावदेव। अतः साधुदायी, साधुतया सुष्ठुरूपेण सम्यक् प्रकारेण यः ददाति सः साधुदायी। अत्र तच्छीलार्थः सर्वः नापेक्षितः इति अस्ति। अतः साधु उपपदे दा धातोः णिनि प्रत्ययः भवति। णिनि इत्यस्य इन् अवशिष्यते, साधु दा इन्। एकं सूत्रं वर्तते, आतो युक् चण् कृतोः तेन युगागमः भवति, तस्य य अवशिष्यते। साधु दा य इन्, साधु दा इन् विभक्तिकार्यं कुर्मः। साधुदायी, साधुदायिनौ, साधुदायिनः एवं रूपाणि अत्र सिद्धानि भवन्ति। एवं ब्रह्म वदति, तस्य ब्रह्म वक्तुं शीलं नास्ति। ब्रह्म अर्थात् वेदः अथवा ब्रह्मज्ञानम् ईश्वरः, तद्विषये यः वदति सः ब्रह्मवादी भवति। यत्र ब्रह्मन् उपपदे वद धातोः णिनिः भवति, अत उपधायाः इत्यनेन उपधः दीर्घः भवति। न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भवति। तथा विभक्तिकार्यं कृत्वा ब्रह्मवादी, ब्रह्मवादिनौ, ब्रह्मवादिनः इमानि उदाहरणानि तत्र सिद्धानि भवन्ति। एतदुदाहरणं तत्र सिद्धं भवति। अतः एतदर्थम् एतद्वार्तिकद्वयस्य अपेक्षा अस्ति यत् तच्छीलार्थः यदि नास्ति तदापि तच्छीलार्थः यदा नास्ति तदा णिनि प्रत्ययः अपेक्षितः इति। यदि तच्छीलार्थविवक्षा अस्ति, साधु दातुं यस्य शीलम् अस्ति, ब्रह्म वक्तुं यस्य शीलम् अस्ति, तदा तु सूत्रेणैव णिनिः सिद्धः। परन्तु तच्छीलार्थविवक्षा यदि नास्ति तदा अपि अत्र णिनिः भवतु, तदर्थम् एतद् वार्तिकद्वयम् अपेक्षितम् इति अत्र भावः। स्पष्टं वा मान्यः? आं महोदय, स्पष्टम्। धन्यवादः। ततः अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रमस्ति कर्तर्युपमाने इति। कर्तरि सप्तमी विभक्तेः एकवचनं भवति। कर्तृ इति शब्दस्य उपमाने एतदपि सप्तमी विभक्तेः एकवचनान्तं भवति। सुपजातोणिनिस्ताच्छिल्ये इत्यतः सुपि णिनिः इति अनुवर्तते। धातोः प्रत्ययः परश्च एते च अधिकाराः अत्र सम्बद्धाः भवन्ति मान्यः। शेषपूरणेन सूत्रार्थः उक्तः, णिनिः स्यात् इति। हम्म? सम्यक्तया सूत्रार्थः यदि सरलतया ज्ञातव्यः तर्हि तत्र उपमानवाचकं यत् सुबन्तम् तद् यदि कर्तृपदं भवेत्, किं पदं भवेत्? कर्तृपदं भवेत्। कर्ता नाम स्वतन्त्रः कर्ता। कर्तृपदम् उपपदम् अपेक्षितं, किञ्च तद् उपमानवाचकमपि अपेक्षितम्। उपमान मानसे उपमेयस्य च विषये भवन्तः जानीयुः। चन्द्र इव मुखम्, अत्र मुखम् उपमेयम् अस्ति, उपमानं चन्द्रः अस्ति। हम्म? उपमया यस्य सादृश्यम् उच्यते, येन पदार्थेन यस्य पदार्थस्य सादृश्यम् उच्यते तद् उपमेयम्। येन सह सादृश्यम् उच्यते तत् उपमानं। चन्द्रः उपमानम्, उपमेयं मुखं। तद्वद् अत्रापि अवगन्तव्यम्। उपमानानि सामान्यवचनैः इति समासादिषु अपि उपमानचर्चा क्रियते। उपमितं व्याघ्रादिभिः सामान्या प्रयोगे इति सूत्रे च उपमेयचर्चा अपि क्रियते। अस्य परिचायकः इव इति शब्दः भवति उपमाप्रसङ्गे।
उपमानोपमेयोः मध्ये स्पष्टप्रतिपादकम् अव्ययम् इव इति भवति। तद् वयम् उदाहरणे द्रक्ष्यामः। सम्यक्। अत्र सूत्रार्थं स्पष्टयितुम् अग्रे किञ्चित् कथयति। उपपदार्थः कर्ता प्रत्ययार्थ प्रत्ययार्थस्य कर्तुः उपमानम्। नाम अत्र क्षणमेकं श्रूयते खलु मन्यः? आं महोदय श्रूयते। धन्यवादः। तत्र उपपदस्य अर्थः यः अस्ति कर्ता, कर्तरि उपमानम्, नाम कर्ता कीदृशः अपेक्षितः, उपमानभूतः। उपपदस्य अर्थः कः? कर्ता, नाम उपपदमत्र कर्तृपदमपेक्षितम्। हम्म? उपपदार्थः यः कर्ता सः प्रत्ययार्थस्य कर्तुः उपमानं भवति। हम्म? प्रत्ययार्थः यः कर्ता अस्ति तस्य कर्तुः उपमानम् अत्र उपपदं भवति। अर्थात् एतेन कः प्रत्ययः विधीयते? णिनि प्रत्ययः। णिनि प्रत्ययः कीदृशः प्रत्ययः अस्ति? कृत् प्रत्ययः। कृत् प्रत्ययः कस्मिन् अर्थे विधीयते? कर्तुः अर्थे विधीयते। हम्म। अतः उपपदम् अत्र किम् भवेत्? कर्ता भवेत्। तत् कर्ता उपमानमेव, परन्तु कस्य उपमानं तत्? तत् एकस्य अन्यस्य कर्तुः उपमानम् अस्ति। सः अन्यः कर्ता कः? प्रत्ययार्थः यः अस्ति। कृत् प्रत्ययः णिनिः, णिनिः कृत् प्रत्ययः, कर्तरि कृत् भवति। कृत् प्रत्ययः कर्तुः अर्थे भवति। अतः तस्य उपमानम् अत्र उपपदं कर्तृपदं भवति। तद् उदाहरणे समन्वयनं कृत्वा दर्शयामि, पश्यन्तु। उष्ट्रः इव क्रोशति, उष्ट्रक्रोशी। सम्यक्। उपपदं किम् अस्ति? उष्ट्रः। कर्तृपदमेव तत्। उपमानं च कृशधातोः प्रत्ययः कः भवति? णिनि प्रत्ययः। कृशणिन्, कृश णिनि, कृश इनि, उपधा वृद्धि, क्रोश इनि, क्रोशिन्, क्रोश इन्, क्रोशिन् इति शब्दः सिद्धः भवति। तर्हि क्रोश क्रियायाः कर्ता कः अस्ति? कश्चन गर्धबादिः यः उष्ट्रवत् क्रोशं करोति, ऊंट की तरह चिल्लाता है। हम्म? अतः प्रत्ययः अस्ति णिनिः, तत् प्रत्ययः, तस्य प्रत्ययस्य अर्थः अस्ति कर्ता, कर्तरि कृत् इत्युक्तत्वात्। सः कश्चन गर्दबादिः अस्ति, उपमेयभूतः। तस्य उपमानं, तस्य प्रत्ययार्थस्य कर्तुः, नाम प्रत्ययार्थः कर्ता, सः कः? अत्र गर्धबादिः। तस्य उपमानम् अत्र उपपदम्, उपपद भूतः कर्ता अस्ति कश्चन अन्यः उपमानभूतः, उष्ट्रः। किमपि नास्ति, विशिष्ट शब्दैः उक्तम् अस्ति, नाम अस्मिन् उदाहरणे कर्तृद्वयं भवति। उपमानकर्ता एकः, उपमेयकर्ता कर्ता अपरः। उपमानकर्ता कर्ता अत्र उष्ट्रः वर्तते, उपमेयकर्ता कश्चन गर्दबादिः अथवा यः कोऽपि यः उष्ट्रवत् आक्रोशम् अथवा क्रोशनं करोति सः। अतः उष्ट्रक्रोशी उष्ट्रक्रोशिन्सु विभक्तिकार्यकृते उष्ट्रक्रोशी, उष्ट्रक्रोशिनौ, उष्ट्रक्रोशिनः एव रूपाणि भवन्ति। पङ्क्तेः अर्थः स्पष्टः खलु मान्यः? गृहीतो वा?
आं महोदय गृहीतम्। अन्यदुदाहरणमस्ति ध्वांक्षरावी। ध्वांश इव रौति। ध्वांशः नाम काकः। ध्वांशः काकः। काक इव यः रौति शब्दं करोति रुशब्दे। ध्वांश उपपदे रुशब्द रु इति धातोः णिनि प्रत्ययः तस्य इन् अवशिष्यते। अचुङ् इत्यनेन रु इत्यत्र विद्यमानस्य उकारस्य वृद्धिः भवति। ध्वांश रौ इन् एचो यवायावः इत्यनेन अवादेशः ध्वांश राव इन् ध्वांश राविन् विभक्ति कार्ये कृते ध्वांश रावि ध्वांश राविणौ ध्वांश राविणः एवं रूपं भवति। तर्हि अत्रापि उपपदम् उपमानकर्तृभूतं रुधातोः कर्ता तु सः यः कोऽपि यः काकवत् शब्दं करोति सः ध्वांशरावी भवितुम् अर्हति। अपि च एतद् उदाहरणद्वयमेव अत्र भविष्यति इति नास्ति। अन्यानि अपि उदाहरणानि भवितुम् अर्हन्ति। गजः इव चलति यः सः गज चाली। एवं खलु गजचाली चलधातोः णिनि उपधावृत्ति इत्यादि। गजः इव गच्छति सः गजगामी। स्त्रीलिङ्गे अपि भवितुम् अर्हन्ति उष्ट्रक्रोशिनी ध्वांक्षराविणी एकवचने तत्र नान्तलक्षणानि भविष्यति। गजचालिनी गजगामिनी एवं स्त्रीलिङ्गे नपुंसकलिङ्गे अपि भवितुम् अर्हन्ति रूपाणि। अतः अस्य सूत्रस्य पुस्तके प्रदत्तम् एतद् उदाहरणद्वयमेव भवति इति नास्ति। भवन्तः अन्यानि अपि शतशः उपमानपदानि कर्तृरूपाणि स्वीकर्तुं शक्नुवन्ति। शतशः धातून् स्वीकृत्य च तेभ्यः णिनि प्रत्ययं योजयित्वा अनेक उदाहरणसिद्धिः कर्तुम् अत्र शक्यते। तदर्थं रिक्तकाले भवन्तः चिन्तनं कर्तुं शक्नुवन्ति कथं कथम् उदाहरणं एतत् सूत्रं पठित्वा यदि एतस्य सूत्रस्य एव विषयः न अन्येषामपि केषाञ्चन तु तानि एव उदाहरणानि भवन्ति। यथा ब्रह्मणि वदः एतस्य उदाहरणं तु ब्रह्मवादी इत्येव भविष्यति। यतः उपपदमपि निर्दिष्टमस्ति धातुरपि निर्दिष्टः वर्तते। सुपजातुर्णयस्थाच्छील्य इत्यस्य बहूनि उदाहरणानि भवितुम् अर्हन्ति। अतः तादृशसन्दर्भे भवन्तः अन्यानि अपि उदाहरणानि यदि विंशतिः पञ्चविंशतिः पञ्चविंशतिम् उदाहरणानि विचिन्त्य यदि लिखन्ति तदा सः विषयः चिरं यावत् बुद्धौ तिष्ठति। एवं कर्तर्युपमाने इत्यस्यापि अत्र तु उष्ट्रक्रोशी ध्वांशराव् इति अस्ति। यदि अन्यानि अपि भवन्तः विंशतिपञ्चविंशतिम् उदाहरणानि तत्र बुद्धौ संस्थाप्य विचिन्त्य लिखन्ति यदि एषः विषयः दृढः भवति भाषासौष्ठवं च तदा वर्धते। यतः सर्वमपि अभ्यासाधीनम्। अग्रे उच्यते अताच्छील्यार्थं जात्यर्थं च सूत्रम् एव। तत्र भवतु नाम कर्ता उपमानरूपम् उष्ट्रक्रोशी इत्यत्र अथवा तत्र ध्वांशरावी इत्यत्र च अस्ति तु सुबन्तमेव खलु। अतः किं सुप्यजातोऽणिनिस्ताच्छील्ये इत्यनेनैव णिनिः न भवितुमर्हति वा इति चेत् तथा न। किमर्थम्? यतोहि प्रकृते अताच्छील्यार्थं नाम तच्छीलः नास्ति चेदपि णिनिः अपेक्षितः। क्षणमेकं तत्र चार्जर् योजयामि। नाम तच्छीलार्थः नास्ति चेदपि एषः णिनिः अपेक्षितः। एतदर्थं सूत्रस्य अपेक्षा अस्ति। किञ्च उष्ट्रः नाम पशूनां कश्चन जातिविशेषः अस्ति। ध्वांशः नाम पक्षिणां कश्चन जातिविशेषः अस्ति।
अतः जातिवाचिनि उपपदे सति णिनिः न स्यात्। सुप्रजातौ णिनिस्ताच्छील्ये इत्यनेन यतः तत्र अजातौ इत्युक्तम्। अतः जातिवाचके उपमाने सत्यपि तत्र णिनि प्रत्ययः भवतु तदर्थं कर्तर्युपमाने इत्यस्य सूत्रस्य अपेक्षा अस्ति। अतः सूत्रं व्यर्थं नास्ति इति भावः। अवगता पङ्क्तिः मान्यः? अस्तु, अवगतम्। अतः एतत् सूत्रं तु श्रूयते वा? आं, श्रूयते वा महोदय? श्रूयते, श्रूयते। अतः एतत् सूत्रं तु जातिवाचकानां कृते एव अस्ति वा? कर्तर्युपमाने उपमाने आम्, न, जाति भिन्नवाचकाः श्रूयते अपि वा? यदि सन्ति। मान्यः, श्रूयते खलु मम शब्दः? आम् आम् श्रूयते महोदय। जाति भिन्नवाचकाः अपि यदि सन्ति तदापि भविष्यन्ति, परन्तु तच्छीलार्थः न अपेक्षितः। अपि च पुनः वदति वा एकवारं? अहं कट् जातं मध्ये वदामि पुनः मान्यः, वदति। वदामि मान्यः। अधुना श्रूयते खलु? आम् श्रूयते महोदय, श्रूयते, वदतु। अस्तु अस्तु, हा। जातिवाचकाः यदि न सन्ति केऽपि शब्दाः, तदापि एतेन सूत्रेण णिनिः वक्तुं शक्यते यदि तच्छीलार्थविवक्षा नास्ति। यथा अताच्छील्यार्थम् इत्युक्तम्। आम्, यदि तच्छीलविवक्षापि अस्ति, कर्ता उपमानभूतः अजातिवाचकः अपि अस्ति, तदा तु गतसूत्रेणैव णिनिः सिद्धः। अतः अस्मिन् द्वयोः एकस्य अभावः अथवा द्वयोः अपि अभावः अपेक्षितः, तदा एतस्य सूत्रस्य प्रयोजनं भवति। द्वयोः नाम किम्? तच्छीलार्थः नापेक्षितः, तच्छीलार्थस्य अभावः अपेक्षितः। अपि च अजातौ इति नापेक्षितं, जातिः इति अपेक्षितम्। द्वयोः कश्चन एकः अस्ति एकः नास्ति तदापि सूत्रस्य चारितार्थ्यमस्ति। यथा जातिवाचकं तु अस्ति, परन्तु तच्छीलार्थः तत्र गम्यमानः अस्ति, तदापि एतेनैव सूत्रेण णिनिः वक्तव्यः। तच्छीलार्थः नास्ति, परन्तु जातिवाचकता वर्तते, तदापि अस्य सूत्रस्य अपेक्षा अस्ति। सामान्यतः अधिके भ्रमेण पतनीयं चेत् एतत्तु वयं बुद्धौ स्थापयितुं शक्नुमः। आम्, एतेन सूत्रेण यदि णिनिः प्रत्ययः करणीयः, तर्हि तच्छीलार्थस्य अपेक्षा नास्ति, अथवा तच्छीलार्थः यदा न भवति तदापि णिनिः भवतु, किञ्च उपपदं जातिभिन्नवाचकं यदा भवति तदापि णिनिः भवतु, एतदर्थं सूत्रम् अस्ति इति मन्ये। अस्तु महोदय, धन्यवादः महोदय। स्पष्टं खलु? आम् आम् महोदय। हा। अत्र प्रत्युदाहरणद्वयमस्ति, सरलमस्ति, तदपि पश्यामः। कर्तरि किम्? नाम उपपदं कर्तृभूतमेव अपेक्षितम्। अपूपान् इव भक्षयति माशान्। अपूपः मीन्स् तत्र गुडेन केक् पिष्ट, केक् इति किल? न न न न, गुडेन पिष्टेन, केक् तु अस्माकं संस्कृतिरेव नास्ति। गुडेन पिष्टेन च निर्मिता मधुररोटिका विशेषः। निर्मिता रोटिका घृते अथवा तैले निर्मीयते, तत् फ्रै कृत्वा अत्यन्तं प्रसिद्ध माल्पुआ इति हिन्द्यां वदन्ति। अत्यन्तं अस्तु प्रसिद्धं अस्तु। खाद्यं तत् भवति। क्षणमेकम्। अपूपान् इव भक्षति माशान्। अहं दर्शयामि। माल्पुआ का चित्र। एतत् पश्यन्तु महोदय, एतदस्ति, पश्यन्तु, दृश्यते? जानामि महोदय।
हाँ, किं वदन्ति हैदराबादी मध्ये? माल्पुवा एव वदन्ति महोदय। एतद् ममापि अतिप्रियं भवति मुखे। मुखं रसायते एतानि चित्राणि दृष्ट्वा। एतत् गुडे अपि च मधुर पिष्टं, गुडे अपि च गोधूमस्य पिष्टं मिश्रीकृत्य अन्यदपि बहु किमपि अन्तः स्थापयन्ति। अत्यन्तं स्वादु एषः अपूपः भवति। हम्म। श्राद्धविधाने, बहुषु कार्यक्रमेषु, माङ्गलिकेषु कार्यक्रमेषु अस्य अत्यन्तं महत्त्वम् उच्यते। भवतु, अत्र प्रकृतम् आगच्छामि। अपूपानिव भक्षयति माशान्। माशान् तु भवन्तः जानन्ति एव। हम्म। बहुविधाः भवन्ति माषाः अपि। श्वेतमाषाः, कृष्णमाषाः, नाम आवरणं निष्कासितं चेत् श्वेतमाषाः। पुनः स्थूलभूतः राजमाषाः एवं भवन्ति। नाम माषाणां भक्षणं तथा करोति यथा अपूपान् भक्षयति। तर्हि अत्र अपूपान् कर्मपदम् अस्ति, कर्तृपदं नास्ति। तच्छीलमपि नास्ति। अपि च अपूप इति शब्दः जातिवाचकः अपि अस्ति। नाम भक्षणीयपदार्थानां काचित् जातिः अपूपः इति अस्ति। तद्वत् माशान् भक्षयति। अतः अत्र सर्वमस्ति, परन्तु उपपदम् अत्र कर्तृवाचकं नास्ति, कर्मवाचकम् अस्ति, कर्म अस्ति। अतः एव अत्र णिनिः न भवति। अन्यथा अपूपमा अपूपभक्षी इति अनिष्टं रूपं भवति स्म। अतः अत्र अनिष्टं रूपं न भवति। स्पष्टम् अन्यः? आं महोदय, स्पष्टमस्ति। अपि च अपूपस्य विशेषः कः? अपूपः गुडे निर्मीयते। गुडे अपि च घृते निर्मीयते, तत्तु इतोपि स्वादु भवति। अस्तु, उपमाने किम्? उष्ट्रः क्रोशति। अत्र उपमानप्रसङ्गः एव नास्ति। कश्चन अस्ति उष्ट्रः, सः क्रोशनं कुर्वन् अस्ति, तावदेव। अत्र उष्ट्रवत् कश्चन आक्रोशं कुर्वन् अस्ति इति नास्ति। उष्ट्रः क्रोशति इति तावदेव अस्ति। अतः अत्रापि णिनिः न भवति, अन्यथा उष्ट्रक्रोशी इति अनिष्टं रूपं भवति स्म। स्पष्टं मान्यः? आं महोदय, स्पष्टमस्ति। तर्हि अहं चिन्तयामि एतावत् पर्याप्तम् अद्य। भवतामपि मकरसङ्क्रान्तिपर्व अद्य आचर्यते वा, अथवा ह्यः आचरितं वा मन्ये आन्ध्रेषु? श्वः अस्ति महोदय। श्वः भविष्यति, एवं वा? अत्र प्रायः अद्य अस्ति वा इति न ज्ञायते। एकवारं पञ्चाङ्गं द्रक्ष्यामि। अत्र नार्त् तमिळ्नाडुराज्येपि श्वः एव आचर्यते। तमिळ्नाडुराज्ये नार्त् मध्ये नार्त् मध्ये सङ्क्रान्तिः अस्ति वा महोदय भवतः पार्श्वे? आमां महत्पर्व अस्ति। पञ्जाब् मध्ये ह्यः जातम्। पञ्जाब् मध्ये ह्यः प्रवृत्तम् अस्ति। लोहड़ी इति वदन्ति पञ्जाब् मध्ये। अस्तु अत्र अस्तु, तु अवगतम्। अस्माकमपि लोहड़ी इत्येव वदामः, परन्तु मकरसङ्क्रान्तिः नाम विशिष्टं पर्व भवति। अपि च अद्य कः दिनाङ्कः? चतुर्दशदिनाङ्कः अस्ति। चतुर्दशदिनाङ्कः, षट्तिल एकादशी, भोगि सूर्यमकरसङ्क्रमण। आम् आम् आम्। लोहड़ी पर्व भोगि ह्यः। इति वदन्ति। लोहड़ी पर्व ह्यः पञ्जाब् मध्ये प्रवृत्तं। ते मकरसङ्क्रान्तिदिवसात् प्राक्तनदिवसे आचरन्ति। आम्। अद्य माघमासः आरभ्यते सौरमानानुसारं। नाम आं महोदय। वृश्चिकार्कः, नाम वृश्चिकराशौ सूर्यः प्रविशति। अतः माघः आरभ्यते अद्य आरभ्य अस्माकं पञ्चाङ्गानुसारम्। अतः सूर्यस्य मकरप्रवेशः अद्य अस्ति इति कारणतः मकरसङ्क्रान्तिः अद्य अत्र आचर्यमाणा वर्तते नार्त् मध्ये। पञ्जाब् मध्ये लोहड़ी पर्व मकरसङ्क्रान्तितः एकस्मात् दिनात् पूर्वम् आचर्यते। अतः अत्र मकरसङ्क्रान्तिपर्व नार्त् मध्ये दिनद्वयं वस्तुतः भवति, ह्यः अद्य च। अस्तु, तथापि श्वः वा भवतु, कदा वा भवतु, भवतां कृते मकरसङ्क्रान्तेः शुभकामनाः मान्याः इति सम्प्रार्थ्य अद्यतनपाठे कश्चन प्रश्नः अस्ति चेत् वदन्तु, अन्यथा वयं मङ्गलाचरणं कुर्मः।
ॐ भ- आं मान्य। भवतः कृतेऽपि शुभाशयाः अस्तु महोदय। मान्य, धन्योऽस्मि धन्योऽस्मि। लक्ष्मणन् महोदयस्य कृतेऽपि शुभकामना। धन्यवादः आचार्य, धन्यवादः। मङ्गलं कुर्मः। ॐ विश्वानि देव सवितर्दुरितानि परासुवा यद्भद्रं तन्न आसुवा श्रौत्रार्हन्ति चणैर्पुण्यैर्महर्षिभिर्हरदिवम् तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतराम् पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य पूर्वकृदन्तप्रकरणस्यास्य सप्तषष्टितमः एष पाठः अस्माकं क्रमसम्पन्नतां गतः। अग्रिमकक्षायाम् अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः। तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः। शुभदिनं भवतु, आरोग्यं भवतु, पर्व च आह्लादकरं भवतु। नमामः मन्यः।